श्री गणेशाय नमः। राधे राधे प्रिय मित्रों, स्वस्ति वाचन का गायन करने से घर में सुख शांति की प्राप्ति होती है। स्वस्ति वाचन का नित्य गायन करना चाहिए। हरि ओम स्वस्ति नो मिमितामश्विना भगः स्वस्ति देव्यदितिरनर्वणः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतना स्वस्तये वायुमुपब्रुवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिः सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा अभवन्त्वभवः स्वस्तये स्वस्ति नो रुद्रः पात्वगुंहषः स्वस्ति मित्रावरुणा स्वस्ति पथ्ये रेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो वदितये कृधे स्वस्ति पन्था मनुचरेम सूर्या चन्द्रमसाविव पुनर्दधताग्नता जानता संगमे महि स्वस्तयनं तारक्षम् अरिष्टनेमिं महद्भूतं वायसदेवतानाम् असुरग्नमिन्द्रसखं समत्सु बृहद्यशो नाम विवारुहेम अंहो मुञ्च मां गिरसङ्गयं च स्वस्त्या त्रेयं मनसा चतारक्षं प्रयत्पाणिः शरणं प्रपद्ये स्वस्ति संवादे क्वभयन्नो वस्तु सुमाङ्गल्यं ददातु हरिः ॐ आनो भद्राः क्रतवो जन्तु विश्वतो दग्धाशो अपरीतास उद्भिदाः देवानो यथा सदमद्वेधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्राः सुमतिर्यजो यतां देवानागुंरातिरभिनो निवर्ततां देवानागुं सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधं अर्यमरं वरुणगुं सोममस्विना सरस्वतीनः सुभगामयस्करतौ तन्नो बातो मयो बातो भेखजं तन्माता पृथिवी तद्विदाद्यो तदग्रावाणः सोमसुतो मयो भुवस्तस्विना शृणुतं दिशयायुवम् तमीशानं जगतस्तस्तु खस्पतिं धियञ्जन्वमवसे हुमहे वयं पूखानो यथा द्वेदशामसद्भृधैरक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृधश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु गृहस्वामरुतः कृष्णीमातरः शुभं जवानो विदधे कुजग्मयः अग्निजुग्बामनवः सूर्यचक्षसो विश्वेनो देवा अवसागमन्यः भद्रं कर्णैर्भिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गे तुष्टुवा गुं सस्तनूभिर्व्यसे महि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा यत्रा नश्चक्राचरसन्तनूनां पुत्रासु यत्र पितरो
भवन्ति मानो मध्यारीरिकदायुर्गन्तोः अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता सविता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं माध्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्वधमा त्वमजासि गर्वधम्मा अम्बे अम्बिके अम्बालिके नमानयति कश्चन ससत्यस्वकः सुभद्रिकां काम्पीलवासनीं श्रीमन्महागणाधिपतये नमः।